अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। पश्चिमबङ्गालनिर्वाचने द्वितीयचरणात् पूर्वं निर्वाचनायोगस्य कठोरता विधानम्। अभिषेक बैनर्जी इत्यस्य डायमंड हार्बर इति क्षेत्रे महान् विपर्ययः। पक्षापातारोपेषु कारागार संरक्षक प्रभृतिषु अधिकारिषु आपतितः आपत्कोपः। अमित शाहं राजनाथ सिंहं नितिन नवीनं च समेत्य भाजपा दलस्य प्रमुख नेतारः अद्य बंगालराज्ये निर्वाचनरणे स्युः। कांग्रेस दलाय राहुल गांधी कोलकाता हुगली क्षेत्रयोः कुर्यात् जनसभाम्। अपरतः ममता स्वमुख्य मतदातृषु धरति विश्वासम्। अवयस्क पक्षे उच्चतम न्यायालयस्य महान् निर्णयः। कोऽपि न्यायालयः गर्भावस्थायै न कर्तुमर्हति बाध्यम्। 15 वर्षीयायै अवयस्कायै गर्भपातानुमतिः। देशत्रयस्य यात्रावधौ इस्लामाबादनगरं प्राप्तः ईरान देशस्य विदेशमन्त्री। संयुक्तराज्यामेरिकादेशात् विट्कॉफ कुश्नर इत्येतौ अपि प्राप्तौ इस्लामाबादनगरं, किन्तु ईरानदेशः शान्तिवार्तायाः करोति तावत् प्रतिषेधम्। कनिष्ठ लक्ष्य वेध विश्व चषक प्रतियोगितायां शाम्भवी दिव्यांशु युगलं विश्वाभिलेखेन सह स्वर्णपदकं प्राप्तवत्। 4 स्वर्णपदकानि 5 रजतपदकानि 3 कांस्यपदकानि च लब्ध्वा भारतं वर्तते शीर्षस्थाने। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी विगतदिने पश्चिमबंगालस्य जादवपुरे विशाल जनसभां संबोधितवान्। अत्रान्तरे असौ ममता प्रशासनम् आक्षिप्तवान्। सहैव भाजपा इत्येतस्मै दलाय प्राप्यमाणस्य अभूतपूर्वजनसमर्थनस्य विषये प्रतिपादयन् असौ उक्तवान् यत् प्रथमचरणस्य निर्वाचनेन सह राज्ये परिवर्तनं सिद्धं प्रदर्शितमस्ति। तावत् प्रधानमंत्री मोदी आक्षिप्तवान् यत् ममता प्रशासनं केन्द्रस्य जनकल्याणकारी योजनानां लाभं पश्चिमबंगालस्य जनतां यावत् नैव प्रापयति। अथ प्रवर्तमान प्रशासनस्य बंगालस्य वंचित समुदायेषु न कथमपि ध्यानम् अस्ति। जादवपुर और साउथ 24 परगना में बड़ी संख्या में हमारे दलित वंचित वर्ग के भाई बहन रहते हैं। बंगाल में टीएमसी की सरकार है, लेकिन हमारे इन दलित भाई बहनों को, पिछड़े भाई बहनों को इस समाज की सेवा वो नहीं किए। मैं आपको वादा करता हूं, हम करके रहेंगे। हम आपकी सेवा के लिए खप जाएंगे। तत्रैव प्रधानमन्त्रिणः नरेंद्र मोदिनः पश्चिमबंगालस्य दमदम स्थले भव्यं स्वागतं समाचरितम्। तत्र हि प्रधानमन्त्रिणम् अवलोकयितुं तदीयम् अभिनन्दनं च विधातुं महान् जनसमुदायः दृष्टिं गतः। अत्रान्तरे प्रधानमन्त्री मोदी अपि जनसमूहम् अभिवन्दितवान्। अथ प्रेम प्रदर्शनार्थं जनान् प्रति आभारं प्रकटितवान्। तत्र हि पश्चिम बंगाल विधानसभा निर्वाचनम् उद्दिश्य प्रचारः प्रधानमन्त्री मोदी दमदम स्थले अपि जनसभां सम्बोधयन् उक्तवान् यत् तृणमूल कांग्रेस दलस्य गमनं निश्चितमस्ति। यतो हि तृणमूल कांग्रेस दलं महिला विरोधी दलमस्ति। सहैव प्रधानमन्त्री विश्वासं प्रकटितवान् यत् ऐषमः बंगालस्य नारी शक्ति परिवर्तनस्य नेतृत्वं करोति। पश्चिम बंगाल विधानसभायाः द्वितीयचरणस्य मतदानात् प्राक्
निर्वाचनायोगः सावधानपराणि कार्याचरणानि करोति। एतस्मिन् क्रमे निर्वाचनायोगः डायमंड हार्बर इति क्षेत्रे बृहत्तमं कार्याचरणं कुर्वन् तत्रत्यान् आरक्षि अधिकारिणः निलम्बितवान् अस्ति। अवधेयमस्ति यत् एतत् क्षेत्रम् अभिषेक बैनर्जी इत्येतस्य संसदीय क्षेत्रमस्ति। एतस्मिन् विषये आयोगेन स्पष्टं कथितं यत् निर्वाचने कथमपि असावधानता नैव सहिष्यते। केन्द्रीय गृहमन्त्री अथ भाजपा दलस्य वरिष्ठः नेता अमित शाहः अद्य पश्चिम बंगालस्य यात्रायां भवेत्, यत्र असौ अनेकाः जनसभाः सम्बोधयेत्, सहैव मार्गीयं प्रचारमपि कुर्यात्। निर्धारितस्य कार्यक्रमस्य अनुसारम् अमित शाहः सर्वादौ जमालपुर विधानसभा क्षेत्रे जनसभां सम्बोधयेत्, ततः परं तदीयाः क्रमेण अन्याः अपि जनसभाः आयोजिताः स्युः। राज्ये भाजपा दलस्य जनसम्पर्काभियानस्य दृढीकरणदिशि अमित शाहस्य एषा यात्रा महत्वाधायिनी कथ्यमाना अस्ति। केन्द्रीय गृहमंत्री भाजपा दलस्य वरिष्ठ नेता अमित शाह पश्चिम बंगाल निर्वाचनस्य प्रथमचरणस्य मतदानम् आलक्ष्य प्रतिक्रियाः प्रदत्तवान्। सः उक्तवान् यत् बंगालराज्ये प्रचण्डं बहुमतम् आगच्छति। बंगालस्य जनतया विधानसभायाः निर्वाचनस्य प्रथमचरणे सर्वे अभिलेखाः ध्वस्तीकृताः सन्ति। तेन उक्तं यत् भयात् विश्वासं प्रति यात्रा अतीव सम्यक् आरब्धा अस्ति। द्वितीयचरणे अपि एषा यात्रा प्रवर्तिष्यते इति। बंगाल विधानसभा 2026 के चुनाव के प्रथम चरण में मतदान के सारे बंगाल के रिकॉर्ड तोड़ते हुए बंगाल की जनता ने अभूतपूर्व उत्साह और जोश के साथ बंगाल में परिवर्तन के लिए वोट डाला है। आप भय से भरोसे की ओर की एक यात्रा को बहुत अच्छे तरीके से शुरू किए हैं और दूसरे चरण के मतदाता भी भय से भरोसे की यात्रा को आगे बढ़ाएंगे। भाजपा दलस्य राष्ट्रीयाध्यक्षः नितिन नवीनः अद्य पश्चिम बंगालस्य यात्रायां गच्छेत्। तत्र हि असौ विभिन्नेषु कार्यक्रमेषु सहभागितां कुर्यात्। नितिन नवीनः निजयात्रायाः शुभारम्भं बारानगरे आयोजयिष्यमाणेन मार्गीय प्रचारेण कुर्यात्। ततः परम् अशोकनगरे अथ श्रीरामपुरस्य हुगळे स्थले असौ मार्गीयं प्रचारं कुर्यात्। दिनान्ते तावत् नितिन नवीनः हावड़ास्थले आयोजयिष्यमाणे बौद्धिकसम्मेलने स्वसहभागितां समाचरेत्। पश्चिम बंगाल विधानसभा निर्वाचनस्य प्रथमचरणे सम्पन्ने बहुल मतदान प्रकरणे उच्चतम न्यायालयेन हर्षः अभिव्यक्तः। प्रथमचरणे 92% मतदानम् अभवत् इति वीक्ष्य मुख्य न्यायाधीशः अन्ये च न्यायाधीशाः अयं लोकतन्त्रस्य विजयः इत्येवम् अब्रुवन्। मुख्य न्यायाधीशः अवदत् यत् भारतस्य नागरिकत्वेन अहं मतदानप्रतिशतं दृष्ट्वा अतीव हृष्टः अस्मि। यदा जनाः मतदानं कुर्वन्ति तदा लोकतन्त्रं सुदृढं भवति। यदा जनाः स्वस्य मतस्य महत्त्वम् अवगच्छन्ति तदा ते हिंसासु न प्रवर्तन्ते। न्यायमूर्तिः बागची इत्यसौ अवदत् यत् लोकतन्त्रस्य कृते अयं शुभसङ्केतः अस्ति यत् मतदानप्रक्रियायां काचित् महती हिंसाघटना नाभवत्। अपरत्र सॉलिसिटर जनरल इति पदासीनः तुषार मेहता इत्यपि अब्रवीत् यत् मतदानम् ऐतिहासिकमस्ति इदम्। अतः सुचारु मतदानप्रक्रियायां सम्पन्नां कर्तुं केन्द्रीयारक्षिबलैः उत्कृष्टं कार्यं कृतम् अस्ति। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अद्य जयपुरं गच्छेत्, यत्र असौ राजस्थान विश्वविद्यालयस्य 35तमे दीक्षान्तसमारोहे उपस्थितः स्यात्। तत्र हि उपराष्ट्रपतिः जयपुरे स्थिते भगवता महावीर कर्करोग चिकित्सालयेन अथ अनुसन्धानकेन्द्रद्वारा आयोजयिष्यमाणेन 23तमे कर्करोगोत्तर जीवी दिवसाचरणे अपि सहभागितां समाचरेत्। कृषि कृषक कल्याण मंत्रालयेन लखनऊ नगरे उत्तर क्षेत्रीय कृषि सम्मेलनस्य आयोजनं कृतम्। अस्मिन् सम्मेलने केन्द्रीय कृषि मंत्री शिवराज सिंह चौहानः अथ उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अपि उपस्थितः आसीत्। अस्मिन् अवसरे कृषि मंत्री उत्तर प्रदेशे खाद्यान्नोत्पादनस्य प्रशंसां कृतवान्। देशे अन्नभण्डाराणां विषये भाषमाणः शिवराज सिंह अवदत् यत्
अद्य अन्नस्य भण्डाराः पूर्णाः सन्ति। सः उक्तवान् यत् प्रधानमन्त्रिणः नेतृत्वे देशः निरन्तरं प्रगतये नूतनमानदण्डान् निर्धारयति। सः अपि अवदत् यत् अद्य भारतस्य बासमती सुगन्धः कनाडादेशात् आरभ्य संयुक्तराज्य अमेरिकादेशपर्यन्तं जनान् आकर्षयति। बिहारराज्ये भाजपादलस्य प्रथमः मुख्यमन्त्री सम्राट् चौधरी इत्यसौ सदने बहुमतं सिद्धवान्। राजददलस्य नेतुः तेजस्वी यादवस्य नेतृत्वे विपक्षः मतदानस्य आग्रहं न कृतवान्। ततो अनन्तरं सभापतिना ध्वनिमतेन सम्राट् चौधरी इत्येतस्य विश्वासमतप्रस्तावः पारितः इति घोषितम्। अतः पूर्वं सदने विश्वासमतप्रस्तावे एनडीए संयुतेः अथ विपक्षस्य च नेतॄणां मध्ये वाग्विवादः अभवत्। प्रस्तावपक्षे एनडीए संयुत्या 43 सदस्यीय विधानसभायां 2 आसनानां प्रबलं बहुमतं प्राप्तम्। राष्ट्रीय स्वयंसेवक संघस्य सरकार्यवाह दत्तात्रेय होसबाले इत्यसौ संयुक्तराज्य अमेरिकादेशं गतः अस्ति। तत्र ह्यसौ वाशिंगटन डीसी इत्यत्र आयोजितं कार्यक्रमं सम्बोधितवान्। अथ प्रकृतिमानवयोः मध्यगतेषु सम्बन्धेषु निजविचारान् व्यक्तवान्। दत्तात्रेय होसबोले इत्यसौ इतोपि कथितवान् यत् सर्वे अपि वयम् एकमात्र सत्यस्य अंशरूपाः। अतः एतेनैव विचारेण अस्माभिः प्रकृत्याः सर्वैः जीवैः सह सन्तुलिताः सम्मानजनकाः च सम्बन्धाः स्थापनीयाः। संयुक्तराज्य अमेरिकादेशेन मध्य एशिया क्षेत्रे शान्तिसन्धारणार्थम् एकः इतोपि पदक्रमः उत्थापितः। व्हाइट हाउस इत्येतस्य प्रेस सेक्रेटरी इति पदे दायित्वं निभालयन्ती कैरोलिन लेविट इत्येषा विज्ञापितवती यत् राष्ट्रपतिना ट्रम्प इत्येतेन निर्णयः कृतः यदसौ विशेषं दूतद्वयं पुनः एकवारम् इस्लामाबादनगरं प्रेषयिष्यति इति। असौ कथितवती यत् ईरानदेशः साक्षात् वार्तां समीहते। अतः संयुक्तराज्य अमेरिकादेशस्य दूतद्वयं पाकिस्तानमुपेत्य ईरान पक्षं श्रोष्यन्ति। एतस्मिन् सन्दर्भे लेविट इत्येषा स्वीकारात्मक प्रगतेः आशां प्रकटितवती। अथ उक्तवती यत् आवश्यकतानुगुणम् उपराष्ट्रपतिः अपि पाकिस्तानदेशं गन्तुं शक्नोति। अथ खेलवार्तासु कनिष्ठ लक्ष्य वेध विश्व चषक प्रतियोगितायां शाम्भवी दिव्यांशु युगलं विश्वाभिलेखेन सह स्वर्णपदकं प्राप्तवत्। एतस्यां प्रतियोगितायां साम्प्रतं यावत् 4 स्वर्णपदकानि 5 रजतपदकानि 3 कांस्यपदकानि च लब्ध्वा भारतं शीर्षस्थानं भजते। एतद्वार्तासंस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।